सर्गः। एवमुक्तस्तु रामेण परां व्रीडामुपागमत्। शत्रुघ्नो वीर्यसम्पन्नो मन्दं मन्दम् उवाचः। अधर्मं विद्मकाकुत्स्थ अस्मिन्नर्थे नरेश्वर। कथं तिष्ठत्सु ज्येष्ठेषु कनीयानभिषिच्यते। अवश्यं करणीयं च शासनं पुरुषर्षभ। तव चैव महाभाग शासनं दुरतिक्रमम्। त्वत्तो मया श्रुतं वीर श्रुतिभ्यश्च मया श्रुतं। नोत्तरं हि मया वाच्यं मध्यमे प्रतिजानति। व्याहृतं दुर्वचो घोरं हन्तास्मि लवणं मृधे। तस्यैवं मे दुरुक्तस्य दुर्गतिः पुरुषर्षभ। उत्तरं न हि वक्तव्यं ज्येष्ठेनाभिहिते पुनः। अधर्मसहितं चैव परलोकविवर्जितम्। सोऽहं द्वितीयं काकुत्स्थ न वक्ष्यामीति चोत्तरम्। मा द्वितीयेन दण्डो वै निपतेन्मयि मानद। कामकारो ह्यहं राजन् स्तवास्मि पुरुषर्षभ। अधर्मं जहि काकुत्स्थ मत्कृते रघुनन्दन। एवमुक्ते तु शूरेण शत्रुघ्नेन महात्मना। उवाच रामः संहृष्टो भरतं लक्ष्मणं तथा। संभारानभिषेकस्य आनयध्वं समाहिताः। अद्यैव पुरुषव्याघ्रमभिषेक्ष्यामि राघवम्। पुरोधसं च काकुत्स्थ नैगमान् ऋत्विजस्तथा। मन्त्रिणश्चैव तान् सर्वान् आनयध्वं ममाज्ञया। राज्ञः शासनमाज्ञाय तथा कुर्वन् महारथाः। अभिषेकसमारम्भं पुरस्कृत्य पुरोधसम्। प्रविष्टा राजभवनं राजानो ब्राह्मणास्तथा। ततोऽभिषेको बभृधे शत्रुघ्नस्य महात्मनः। सम्प्रहर्षकरः श्रीमान् राघवस्य पुरस्य च। अभिषिक्तस्तु काकुत्स्थो बभौ चादित्यसन्निभः। अभिषिक्तः पुरा स्कन्दः सेन्द्रैरिव दिवौकसैः। अभिषिक्ते तु शत्रुघ्ने रामेणाक्लिष्टकर्मणा। पौराः प्रमुदिताश्चासन् ब्राह्मणाश्च बहुश्रुताः। कौशल्या च सुमित्रा च मङ्गलं केकयी तथा। चक्रुस्ता राजभवने याश्चान्या राजयोषितः। ऋषयश्च महात्मानो यमुनातीरवासिनः। हतं लवणमाशंसुः शत्रुघ्नस्याभिषेचनात्। ततोऽभिषिक्तं शत्रुघ्नं मङ्कमारोप्य राघवः। उवाच मधुरां वाणीं तेजस्तस्याभिपूरयन्। अयं शरस्त्वमोघस्ते दिव्यः परपुरञ्जयः। अनेन लवणं सौम्य हन्तासि रघुनन्दन। सृष्टः शरोऽयं काकुत्स्थः
यदा शेते महार्णवे स्वयंभूरजितो दिव्यो यं नापश्यन् सुरासुराः अदृश्यः सर्वभूतानां तेनायं हि शरोत्तमः सृष्टः क्रोधाभिभूतेन विनाशार्थं दुरात्मनोः मधुकैटवयोर्वीर विघाते सर्वरक्षसाम् स्रष्टुकामेन लोकान् स्त्रीन् स्तौ चानेन हतौ युधि तौ हत्वा जनभोगार्थे कैटभं तु मधुं तथा अनेन शरमुख्येन ततो लोकांश्चकारसः नायं मया शरः पूर्वं रावणस्य वधार्थिना मुक्तः शत्रुघ्नभूतानां महान् ह्रासो भवेदिति यच्च तस्य महच्छूलं त्र्यम्बकेण महात्मना दत्तं शत्रुविनाशाय मधोरायुधमुत्तमम् तत्सन्निक्षिप्य भवने पूज्यमानं पुनः पुनः दिशः सर्वाः समासाद्य प्राप्नोत्याहारमुत्तमम् यदा तु युद्धमाकाङ्क्षन् कश्चिदेनं समाह्वयेत् तदा शूलं गृहीत्वा तु भस्मरक्षः करोति सत्वं पुरुषशार्दूल तमायुध विना कृतम् अप्रविष्टं पुरं पूर्वं द्वारितिष्ठ धृतायुधः अप्रविष्टं च भवनं युद्धाय पुरुषर्षव आह्वयेथा महाबाहो ततो हन्तासि राक्षसम् अन्यथा क्रियमाणे तु ह्यवध्यः स भविष्यति यदि त्वेवं कृतं वीर विनाशमुपयास्यति एतत्ते सर्वमाख्यातं शूलस्य च विपर्ययः श्रीमतः शितिकण्ठस्य कृत्यं हि दुरतिक्रमम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 63तमः सर्गः। अथ 64तमः सर्गः। एवमुक्त्वा तु काकुत्स्थं प्रशस्य च पुनः पुनः पुनरेवापरं वाक्यमुवाच रघुनन्दनः इमान्यश्वसहस्राणि चत्वारि पुरुषर्षभ रथानां 2 सहस्रे च गजानां 100मुत्तमम् अन्तरापणवीथ्यश्च नानापण्योपशोभिताः अनुगच्छन्तु काकुत्स्थं तथैव नटनर्तकाः हिरण्यस्य सुवर्णस्य नियुतं पुरुषर्षभ आदाय गच्छ शत्रुघ्न पर्याप्तधनवाहनः बलं च सुभृतं वीर हृष्टतुष्टमनुद्धतं सम्भाषा सम्प्रदानेन रञ्जयस्व नरोत्तम नैहर्थास्तत्र तिष्ठन्ति न दारा न च बान्धवाः सुप्रीतो भृत्यवर्गस्तु यत्र तिष्ठति राघव अतो हृष्टजनाकीर्णां प्रस्थाप्य महतीं चमूम् एक एव धनुष्पाणिर्गच्छत्वं मधुनो वनम् यथा त्वां न प्रजानाति गच्छन्तं युद्धकाङ्क्षिणम् लवणस्तु मधोः पुत्रस्तथा गच्छेरशङ्कितम्
न तस्य मृत्युरन्योऽस्ति कश्चिद्धि पुरुषर्षभ दर्शनं योऽभिगच्छेत स बध्यो लवणेन हि स ग्रीष्म अपयाते तु वर्षारात्र उपागते हन्यास्त्वं लवणं सौम्य स हि कालोऽस्य दुर्मतेः महर्षींस्तु पुरस्कृत्य प्रयान्तु तव सैनिकाः यथा ग्रीष्मावशेषेण तरेयुर्जाह्नवी जलम् तत्र स्थाप्य बलं सर्वं नदीतीरे समाहितः अग्रतो धनुषा सार्धं गच्छत्वं लघुविक्रम एवमुक्तस्तु रामेण शत्रुघ्नस्तान् महाबलान् सेनामुख्यान् समानीय ततो वाक्यमुवाचः एते वो गणिता वासा यत्र तत्र निवत्स्यथ स्थातव्यं चाविरोधेन यथा बाधा न कस्यचित् तथा तांस्तु समाज्ञाप्य प्रस्थाप्य च महद्बलं कौशल्यां च सुमित्रां च कैकेयीं चाभ्यवादयत् रामं प्रदक्षिणीकृत्य शिरसाभिप्रणम्य च लक्ष्मणं भरतं चैव प्रणिपत्य कृताञ्जलिः पुरोहितं वसिष्ठं च शत्रुघ्नः प्रयतात्मवान् रामेण चाभ्यनुज्ञातः शत्रुघ्नः शत्रुतापनः प्रदक्षिणमथो कृत्वा निर्जगाम महाबलः प्रस्थाप्य सेनामथ सोऽग्रतस्तदा गजेन्द्रवादि प्रवरौघसङ्कुलाम् उवाच मासं तु नरेन्द्र पार्श्वत स्त्वथ प्रयातो रघुवंशवर्धनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुष्षष्टितमः सर्गः। अथ पंचषष्टितमः सर्गः। प्रस्थाप्य तु बलं सर्वं मासमात्रोषितः पथि एक एवाशु शत्रुघ्नो जगाम त्वरितं तदा द्विरात्रमन्तरे शूर पुष्य राघवनन्दन वाल्मीकेराश्रमं पुण्य मगच्छत् वासमुत्तमम् सोऽभिवाद्य महात्मानं वाल्मीकिं मुनिसत्तमम् कृताञ्जलिरथो भूत्वा वाक्यमेतदुवाचः भगवन् वस्तुमिच्छामि गुरोः कृत्यादिहागतः श्वः प्रभाते गमिष्यामि प्रतीचीं वारुणीं दिशम् शत्रुघ्नस्य वच श्रुत्वा प्रहस्य मुनिपुङ्गवः प्रत्युवाच महात्मानं स्वागतं ते महायशः स्वमाश्रममिदं सौम्य राघवाणां कुलस्य वै आसनं पाद्यमर्घ्यं च निर्विशङ्कः प्रतीच्छ मे प्रतिगृह्य तदा पूजां फलमूलं च भोजनं भक्षयामास काकुत्स्थस्तृप्तिं च परमां गतः स भुक्त्वा फलमूलं च महर्षिं तमुवाच पूर्वा यज्ञविभूतियं कस्याश्रमसमीपतः तत्तस्य भाषितं श्रुत्वा वाल्मीकिर्वाक्यमब्रवीत्
शत्रुघ्न शृणु यस्येदं बभूवायतनं पुरा युष्माकं पूर्वको राजा सुदासस्तस्य भूपतेः पुत्रो वीरसहो नाम वीर्यवान् अतिधार्मिकः स बाल एव सौदासो मृगयामुपचक्रमे चञ्चूर्यमाणं ददृशे स शूरो राक्षसद्वयम् शार्दूलरूपिणौ घोरौ मृगान् बहुसहस्रशः भक्षमाणा वसन्तुष्टौ पर्याप्तिं नैव जग्मतुः स तु तौ राक्षसौ दृष्ट्वा निर्मृगं च वनं कृतं क्रोधेन महताविष्टो जघानैकं महेशुना विनिपात्य तमेकं तु सौदासः पुरुषर्षभः विज्वरो विगतामर्षो हतं रक्षो ह्युदैक्षत निरीक्षमाणं तं दृष्ट्वा सहायं तस्य रक्षसः सन्तापमकरोद्घोरं सौदासं चेदमब्रवीत् यस्मादनपराधं तं सहायं मम जघ्निवान् तस्मात् तवापि पापिष्ठ प्रदास्यामि प्रतिक्रियाम् एवमुक्त्वा तु तद्रक्षः तत्रैवान्तरधीयत कालपर्याययोगेन राजा मित्रसहोऽभवत् राजापि यजते यज्ञमस्याश्रमसमीपतः अश्वमेधं महायज्ञं तं वसिष्ठोऽप्यपालयत् यत्र यज्ञो महानासीत् बहुवर्षगणायुतः समृद्धः परया लक्ष्म्या देवयज्ञसमोऽभवत् अथावसाने यज्ञस्य पूर्ववैरमनुस्मरन् वसिष्ठरूपी राजान मिति होवाच राक्षसः अद्य यज्ञावसानान्ते सामिषं भोजनं मम दीयतामतिशीघ्रं वै नात्र कार्या विचारणा तच्छ्रुत्वा व्याहृतं वाक्यं रक्षसा ब्रह्मरूपिणा सूदान् संस्कारकुशलानुवाच पृथिवीपतिः हविष्यं सामिषं स्वादु यथा भवति भोजनं तथा कुरुत शीघ्रं वै परितुष्येद्यथा गुरुः शासनात् पार्थिवेन्द्रस्य सूदः सम्भ्रान्तमानसः तच्च रक्षः पुनस्तत्र सूदवेषमथाकरोत् स मानुषमथो मांसं पार्थिवाय न्यवेदयत् इदं स्वादु हविष्यं च सामिषं चान्नमाहृतम् स भोजनं वसिष्ठाय पत्न्या सार्धमुपाहरत् मदयन्त्या नरश्रेष्ठ सामिषं रक्षसा हृतम् ज्ञात्वा तदामिषं विप्रो मानुषं भाजनं गतं क्रोधेन महताविष्टो व्याहर्तुमुपचक्रमे यस्मात् त्वं भोजनं राजन् ममैतद्दातुमिच्छसि तस्मात् भोजनमेतत्ते भविष्यति न संशयः। ततः क्रुद्धस्तु सौदासः स्तोयं जग्राह पाणिना वसिष्ठं शप्तुमारेवे भार्या चैनमवारयत्। राजन् प्रभुर्यतोऽस्माकं वसिष्ठो भगवान् ऋषिः
प्रतिशप्तुं न शक्तस्त्वं देवतुल्यं पुरोधसम् ततः क्रोधमयं तोयं तेजोबलसमन्वितं व्यसर्जयत धर्मात्मा ततः पादौ शिशेच च तेनास्य राज्ञस्तौ पादौ तदा कल्माषतां गतौ तदा प्रभृति राजासौ सौदासः सुमहायशाः कल्माषपादः संवृत्तः ख्यातश्चैव तथा नृपः स राजा सह पत्न्या वै प्रणिपत्य मुहुर्मुहुः पुनर्वसिष्ठं प्रोवाच यदुक्तं ब्रह्मरूपिणा तच्छ्रुत्वा पार्थिवेन्द्रस्य रक्षसा विकृतं च तत् पुनः प्रोवाच राजानं वसिष्ठः पुरुषर्षभम् मया रोषपरीतेन यदिदं व्याहृतं वचः नैतच्छक्यं वृथा कर्तुं प्रदास्यामि च ते वरम् कालो 12 वर्षाणि सापश्यान्तो भविष्यति मत्प्रसादाच्च राजेन्द्र अतीतं न स्मरिष्यसि एवं स राजा तं शापमुपभुज्यारिसूदनः प्रतिलेभे पुनः राज्यं प्रजाश्चैवान्वपालयत् तस्य कल्माषपादस्य यज्ञस्यायतनं शुभम् आश्रमस्य समीपेस्य यन्मां पृच्छसि राघव तस्य तां पार्थिवेन्द्रस्य कथां श्रुत्वा सुदारुणां विवेश पर्णशालायां महर्षिमभिवाद्य च इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 65तमः सर्गः। अथ 66तमः सर्गः। यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत् तामेव रात्रिं सीतापि प्रसूता तारकद्वयम् ततोर्धरात्रसमये बालका मुनिदारका वाल्मीकेः प्रियमाचख्युः सीतायाः प्रसवं शुभम् भगवन् रामपत्नी सा प्रसूता तारकद्वयम् ततो रक्षां महातेजः कुरु भूतविनाशिनीम् तेषां तद्वचनं श्रुत्वा महर्षिः समुपागमत् बालचन्द्र प्रतीकाशौ देवपुत्रौ महौजसौ जगाम तत्र हृष्टात्मा ददर्श च कुमारकौ भूतग्नीं चाकरोत्ताभ्यां रक्षां रक्षो विनाशिनीम् कुशमुष्टिमुपादाय लवं चैव तु सद्विजः वाल्मीकिः प्रददौ ताभ्यां रक्षां भूतविनाशिनीम् यस्तयोः पूर्वयो जातः स कुशैर्मन्त्रसत्कृतैः निर्मार्जनीयस्तु तदा कुश इत्यस्य नाम तत् यश्चावरो भवेत्ताभ्यां लवेन सुसमाहितः निर्मार्जनीयो वृद्धाभिर्लवेति च स नामतः एवं कुशलवौ नाम्ना तावुभौ यमजातगौ मत्कृताभ्यां च नामभ्यां ख्यातियुक्तौ भविष्यतः तां रक्षां जगृहुस्तां च मुनिहस्तात् समाहिताः
अकुर्वंश्च ततो रक्षाम् तयोर्विगतकल्मषाः तथा तां क्रियमाणां च वृद्धाभिर्गोत्रनाम च संकीर्तनं च रामस्य सीतायाः प्रसुभौ शुभौ अर्धरात्रे तु शत्रुघ्नः शुश्रावसु महत्प्रियम् पर्णशालां ततो गत्वा मातर्दिष्ट्येति चाब्रवीत् तदा तस्य प्रहृष्टस्य शत्रुघ्नस्य महात्मनः व्यतीता वार्षिकी रात्रि श्रावणी लघुविक्रमा प्रभाते सुमहावीर्यः कृत्वा पौर्वाण्यकीं क्रियाम् मुनिं प्राञ्जलिरामन्त्र्य ययौ पश्चान्मुखः पुनः स गत्वा यमुनातीरम् सप्तरात्रोषितः पथि ऋषीणां पुण्यकीर्तीनामाश्रमे वासमभ्ययात् स तत्र मुनिभिः सार्धं भार्गवप्रमुखैर्नृप कथाभिरभिरूपाभिर्वासं चक्रे महायशाः स काञ्चनाद्यैर्मुनिभिः समेतैः रघुप्रवीरो रजनीं तदानीं कथा प्रकारैर्बहुभिर्महात्मा विरामयामास नरेन्द्रसूनुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे षट्षष्ठितमः सर्गः। अथ सप्तषष्ठितमः सर्गः। अथ रात्र्यां प्रवृत्तायां शत्रुघ्नो भृगुनन्दनम् पपृच्छ च्यवनं विप्रं लवणस्य यथा बलम् शूलस्य च बलं ब्रह्मन् ये च पूर्वं विनाशिताः अनेन शूलमुख्येन द्वन्द्वयुद्धमुपागताः। तस्य तद्वचनं श्रुत्वा शत्रुघ्नस्य महात्मना प्रत्युवाच महातेजाश्च्यवनो रघुनन्दनम् असंख्येयानि कर्माणि यान्यस्य रघुनन्दन इक्ष्वाकुवंशप्रभवे यद्वृत्तं तच्छृणुष्व मे। अयोध्यायां पुरा राजा युवनाश्वसुतो बली मान्धाता इति विख्यातस्त्रिषु लोकेषु वीर्यवान् स कृत्वा पृथिवीं कृत्स्नां शासने पृथिवीपतिः सुरलोकमितो जेतु मुद्योगमकरोन्नृपः इन्द्रस्य च भयं तीव्रं सुराणां च महात्मनां मान्धातरि कृतोद्योगे देवलोकजिगीषया अर्धासनेन शक्रस्य राज्यार्थेन च पार्थिव वन्द्यमानः सुरगणैः प्रतिज्ञामध्यरोहत तस्य पापमभिप्रायं विदित्वा पाकशासन सान्त्वपूर्वमिदं वाक्यमुवाच युवनाश्वजम् राजा त्वं मानुषे लोके न तावत् पुरुषर्षभ अकृत्वा पृथिवीं वश्यां देवराज्यमिहेच्छसि यदि वीरसमग्राते मेदिनी निखिलावशे देवराज्यं कुरुष्वेह सभृत्य बलवाहनः
इन्द्रमेवं ब्रुवाणं तं मान्धाता वाक्यमब्रवीत् क्व मे शक्रप्रतिहतं शासनं पृथिवीतले तमुवाच सहस्राक्षो लवणो नाम राक्षसः मधुपुत्रो मधुवने न ते ज्ञां कुरुते नघ तच्छ्रुत्वा विप्रियं घोरं सहस्राक्षेण भाषितं व्रीडितो वाङ्मुखो राजा व्याहर्तुं न शशाकः आमन्त्र्य तु सहस्राक्षं प्रायात् किञ्चिदवाङ्मुखः पुनरेवागमच्छ्रीमानिमं लोकं नरेश्वरः स कृत्वा हृदये मर्षं सभृत्य बलवाहनः आजगाम मधोः पुत्रं वशे कर्तुमरिन्दमः स काङ्क्षमाणो लवणं युद्धाय पुरुषर्षभः दूतं सम्प्रेषयामास सकाशं लवणस्य सह स गत्वा विप्रियाण्याः बहूनि मधुनः सुतं वदन्तमेवं तं दूतं भक्षयामास राक्षसः चिरायमाणे दूते तु राजा क्रोधसमन्वितः अर्दयामास तद्रक्षः शरवृष्ट्या समन्ततः ततः प्रहस्य तद्रक्षः शूलं जग्राह पाणिना बधाय सानुबन्धस्य मुमोचायुधमुत्तमम् तच्छूलं दीप्यमानं तु सभृत्य बलवाहनं भस्मीकृत्वा नृपं भूयो लवणस्यागमत्करम् एवं स राजा सुमहान् हतः सबलवाहनः शूलस्य तु बलं सौम्य अप्रमेयमनुत्तमम् श्वः प्रभाते तु लवणं बधिष्यसि न संशयः अग्रहीतायुधं क्षिप्रं ध्रुवो हि विजयस्तव लोकानां स्वस्ति चैवं स्यात् कृते कर्मणि च त्वया एतत्ते सर्वमाख्यातं लवणस्य दुरात्मनः शूलस्य च बलं घोरमप्रमेयं नरर्षभ विनाशश्चैव मान्धातुर्यत्नेनाभूच्च पार्थिव त्वं श्वः प्रभाते लवणं महात्मन् बधिष्यसे नात्र तु संशयो मे शूलं विना निर्गतमामिषार्धे ध्रुवो जयस्ते भविता नरेन्द्र इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे सप्तषष्ठितमः सर्गः। अथ अष्टषष्ठितमः सर्गः। कथां कथयतां तेषां जयं चाकाङ्क्षतां शुभम् व्यतीता रजनी शीघ्रं शत्रुघ्नस्य महात्मनः ततः प्रभाते विमले तस्मिन् काले स राक्षसः निर्गतस्तु पुराद् वीरो भक्ष्याहार प्रचोदितः एतस्मिन्नन्तरे वीरः शत्रुघ्नो यमुनां नदीं तीर्त्वा मधुपुरद्वारि धनुष्पाणिरधिष्ठत ततोर्धदिवसे प्राप्ते क्रूरकर्मा स राक्षसः आगच्छत् बहुसाहस्रं प्राणिनां भारमुद्वहन् ततो ददर्श शत्रुघ्नं स्थितं द्वारि धृतायुधं तमुवाच ततो रक्षः
नियमनेन करिष्यसि ईदृशानां सहस्राणि सायुधानां नराधम भक्षितानि मया रोषात् कालेनानुगतो ह्यसि आहारश्चाप्यसम्पूर्णो ममायं पुरुषाधम स्वयं प्रविष्टोऽद्य कथमासाद्य दुर्मते तस्यैवं भाषमाणस्य हसतश्च मुहुर्मुहुः शत्रुघ्नो वीर्यसम्पन्नो रोषादश्रोण्यवासृजत् तस्य रोषाभिभूतस्य शत्रुघ्नस्य महात्मनः तेजोमया मरीच्यस्तु सर्वगात्रैर्विनिष्पतन् उवाच च सुसंक्रुद्धः शत्रुघ्नः स निशाचरम् योद्धुमिच्छामि दुर्बुद्धे द्वन्द्वयुद्धं त्वया सह पुत्रो दशरथस्याहम् भ्राता रामस्य धीमतः शत्रुघ्नो नाम शत्रुघ्नो वधाकाङ्क्षी तवागतः तस्य मे युद्धकामस्य द्वन्द्वयुद्धं प्रदीयताम् शत्रुस्त्वं सर्वभूतानां न मे जीवन् गमिष्यसि तस्मिंस्तथा ब्रुवाणे तु राक्षसः प्रहसन्निव प्रत्युवाच नरश्रेष्ठं दिष्ट्या प्राप्तोऽसि दुर्मते मम मातृश्वशुर्भ्राता रावणो नाम राक्षसः हतो रामेण दुर्बुद्धे स्त्रीहेतोः पुरुषाधम तच्च सर्वं मया क्षान्तम् रावणस्य कुलक्षयम् अवज्ञां पुरतः कृत्वा मया यूयं विशेषतः निहताश्च हि ते सर्वे परिभूतास्तृणं यथा भूताश्चैव भविष्याश्च यूयं च पुरुषाधमाः तस्य ते युद्धकामस्य युद्धं दास्यामि दुर्मते तिष्ठत्वं च मुहूर्तं तु यावदायुधमानये ईप्सितं यादृशं तुभ्यं सज्जये यावदायुधम् तमुवाचाशु शत्रुघ्ना क्व मे जीवन् गमिष्यसि स्वयमेवागतः शत्रुर्न मोक्तव्यः कृतात्मना यो हि विक्लवया बुद्ध्या प्रसरं शत्रवे दिशेत् स हतो मन्दबुद्धिः स्यात् यथा कापुरुषस्तथा तस्मात् सुदृष्टं कुरु जीवलोकं शरैः शितैस्त्वां विविधैर्नयामि यमस्य गेहाभिमुखं हि पापं रिपुं त्रिलोकस्य च राघवस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 68तमः सर्गः। अथ 69तमः सर्गः। तच्छ्रुत्वा भाषितं तस्य शत्रुघ्नस्य महात्मनः क्रोधमाहारयत्तीव्रं तिष्ठ तिष्ठेति चाब्रवीत्। पाणौ पाणिं च निष्पिष्य दन्तान् कटकटाय्य च लवणो रघुशार्दूल माह्वयामास चासकृत्। तं ब्रुवाणं तथा वाक्यं लवणं घोरदर्शनम् शत्रुघ्नो देवशत्रुघ्न इदं वचनमब्रवीत्। शत्रुघ्नो न तदा जातो यदान्ये निर्जितास्त्वया
व्रजत्वं यमसाधनम् ऋषयोऽप्यद्य पापात्मन् मया त्वां निहतं रणे पश्यन्तु विप्रा विद्वांसस्त्रिदशा इव रावणम् त्वयि मद्बाणनिर्दग्धे पतितेऽद्य निशाचर पुरे जनपदे चापि क्षेममेव भविष्यति अद्य मद्बाहु निष्क्रान्तः शरो वज्रनिभाननः प्रवेक्ष्यते ते हृदयं पद्ममंशुरिवार्कजः एवमुक्तो महावृक्षं लवणः क्रोधमूर्छितः शत्रुघ्नो रसि चिक्षेप स च तं शतधाच्छिनत् तद्दृष्ट्वा विफलं कर्म राक्षसः पुनरेव तु पादपांसु बहून् गृह्य शत्रुघ्नायासृजद्बली शत्रुघ्नश्चापि तेजस्वी वृक्षानापततो बहून् त्रिभिश्चतुर्भिरेकैकं चिच्छेदो नतपर्वभिः ततो बाणमयं वर्षं व्यसृजत् राक्षसोपरि शत्रुघ्नो वीर्यसम्पन्नो बिभ्यथे न स राक्षसः ततः प्रहस्य लवणो वृक्षमुद्यम्य वीर्यवान् शिरस्यभ्यहनं शूरं स्रस्ताङ्गः समुमोह वै तस्मिन् निपतिते वीरे हाहाकारो महानभूत् ऋषीणां देवसङ्घानां गन्धर्वाप्सरसां तथा तमवज्ञाय तु हतं शत्रुघ्नं भुवि पातितं रक्षो लब्धान्तरमपि न विवेश स्वमालयम् नापि शूलं प्रजाग्राह तं दृष्ट्वा भुवि पातितं ततो हत इति ज्ञात्वा तान् भक्षान् समुदावहत् मुहूर्ताल्लब्धसंज्ञस्तु पुनस्तस्थौ धृतायुधा शत्रुघ्नो वै पुरद्वारि ऋषिभिः सम्प्रपूजितः ततो दिव्यममोघं तं जग्राह शरमुत्तमं ज्वलन्तं तेजसा घोरं पूरयन्तं दिशो दश वज्राननं वज्रवेगं मेरुमन्दरसन्निभं नतं पर्वसु सर्वेषु संयुगेष्वपराजितम् अश्रिक्चन्दनदिग्धाङ्गं चारुपत्रं पतत्रिणं दानवेन्द्राचलेन्द्राणामसुराणां च दारुणम् तं दीप्तमिव कालाग्निं युगान्ते समुपस्थिते दृष्ट्वा सर्वाणि भूतानि परित्रासमुपागमन् सदेवासुरगन्धर्वं मुनिभिः साप्सरोगणं जगद्धि सर्वमस्वस्थं पितामहमुपस्थितम् उवाच देवदेवेशं भरतं प्रपितामहं देवानां भयसम्मोहो लोकानां संशयं प्रति कच्चिल्लोकक्षयो देव सम्प्राप्तो वायुगक्षयः नेदृशं दृष्टपूर्वं च न श्रुतं प्रपितामह तेषां तद्वचनं श्रुत्वा ब्रह्मा लोकपितामह भयकारणमाचष्ट देवानामभयङ्करः उवाच मधुरां वाणीं शृणुध्वं सर्वदेवताः बधाय लवणस्याजौ
शरः शत्रुघ्नधारितः तेजसा तस्य सम्मूढाः सर्वे स्मः सुरसत्तमाः एष पूर्वस्य देवस्य लोककर्तुः सनातनः शरस्तेजोमयो वत्सा येन वै भयमागतम् एष वै कैटभस्यार्थे मधुनश्च महाशरः सृष्टो महात्मना तेन बधार्थे दैत्ययोस्तयोः एक एव प्रजानाति विष्णुस्तेजोमयं शरम् एषा एव तनु पूर्वा विष्णोस्तस्य महात्मनः इतो गच्छत पश्यध्वं बध्यमानं महात्मना रामानुजेन वीरेण लवणं राक्षसोत्तमम् तस्य ते देवदेवस्य निशम्य वचनं सुराः आजग्मुर्यत्र युध्येते शत्रुघ्नलवणाबुभौ तं शरं दिव्यसङ्काशं शत्रुघ्नकरधारितम् ददृशुः सर्वभूतानि युगान्ताग्निमिवोत्थितम् आकाशमावृतं दृष्ट्वा देवैर्हि रघुनन्दनः सिंहनादं भृशं कृत्वा ददर्श लवणं पुनः आहूतश्च पुनस्तेन शत्रुघ्नेन महात्मना लवणः क्रोधसंयुक्तो युद्धाय समुपस्थितः आकर्णात् स विकृष्याथ तद्धनुर्धन्विनाम्बरः स मुमोच महाबाणं लवणस्य महोरसि उरस्तस्य विदार्याशु प्रविवेश रसातलम् गत्वा रसातलं दिव्यः शरो विबुधपूजितः पुनरेवागमत्तूर्ण मिक्ष्वाकुकुलनन्दनम् शत्रुघ्नशरनिर्भिन्नो लवणः स निशाचरः पपात सहसा भूमौ वज्राहत इवाचलः तच्च शूलं महद्दिव्यं हते लवणराक्षसे पश्यतां सर्वदेवानां रुद्रस्य वशमन्वगात् एकेषु पातेन भयं निपात्य लोकत्रयस्यास्य रघुप्रवीर विनिर्बभावुत्तमचापबाणस्तमः प्रणुद्येव सहस्ररश्मिः ततो हि देवा ऋषिपन्नगाश्च प्रपूजिरेऽप्सरसश्च सर्वाः दिष्ट्या जयो दाशरथेरवाप्त त्यक्त्वा भयं सर्प इव प्रशान्तः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 69तमः सर्गः। अथ 70तमः सर्गः। हते तु लवणे देवाः सेन्द्राः साग्निपुरोगमाः ऊचुः सुमधुरां वाणीं शत्रुघ्नं शत्रुतापनम् दिष्ट्या ते विजयो वत्स दिष्ट्या लवणराक्षसः हतः पुरुषशार्दूल वरं वरय सुब्रत वरदास्तु महाबाहो सर्व एव समागताः विजयाकाङ्क्षिणस्तुभ्यः ममोघं
दर्शनं हिनः देवानां भाषितं श्रुत्वा शूरो मूर्ध्नि कृताञ्जलि प्रत्युवाच महाबाहु शत्रुघ्नः प्रयतात्मवान् इयं मधुपुरी रम्या मधुरा देव निर्मिता निवेशं प्राप्नुयात् शीघ्र मेषमेस्तु वरः परः तं देवाः प्रीतमनसो बाढमित्येव राघवम् भविष्यति पुरी रम्या शूरसेना न संशयः ते तथोक्त्वा महात्मानो दिवमारुरुहुस्तदा शत्रुघ्नोऽपि महातेजास्तां सेनां समुपानयत् सा सेना शीघ्रमागच्छत् श्रुत्वा शत्रुघ्न शासनं निवेशनं च शत्रुघ्नः श्रावणेन समारभत स पुरा दिव्यसङ्काशो वर्षे 12मे शुभे निविष्टः शूरसेनानां विषयश्चाकुतो भयः क्षेत्राणि सस्ययुक्तानि काले वर्षति वासवः अरोगवीरपुरुषा शत्रुघ्न भुजपालिता अर्धचन्द्रप्रतीकाशा यमुनातीरशोभिता शोभिता गृहमुख्यैश्च चत्वरापणवीथिकैः चातुर्वर्ण्यसमायुक्ता नानावाणिज्यशोभिता यच्च तेन पुरा शुभ्रं लवणेन कृतं महत् तच्छोभयति शत्रुघ्नो नानावर्णोपशोभिताम् आरामैश्च विहारैश्च शोभमानां समन्ततः शोभितां शोभनीयैश्च तथान्यैर्दैवमानुषैः तां पुरीं दिव्यसङ्काशां नानापण्योपशोभितां नानादेशगतैश्चापि वणिग्भिरुपशोभिताम् तां समृद्धां समृद्धार्थः शत्रुघ्नो भरतानुजा निरीक्ष्य परमप्रीतः परं हर्षमुपागमत् तस्य बुद्धिः समुत्पन्ना निवेश्य मधुरां पुरीं रामपादौ निरीक्षेऽहं वर्षे 12 आगते ततः सताममरपुरोपमां पुरीं निवेश्य वै विविधजनाभिसंवृताम् नराधिपो रघुपतिपाददर्शने दधे मतिं रघुकुलवंशवर्धनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 70तमः सर्गः। अथ 170तमः सर्गः। ततो 12मे वर्षे शत्रुघ्नो रामपालिताम् अयोध्यां चकमे गन्तु मल्पभृत्य बलानुगः। ततो मन्त्रिपुरोगांश्च बलमुख्यान्निवर्त्य च जगाम हयमुख्येन रथानां च शतेन सह। स गत्वा गणितान् बासान् सप्ताष्टौ रघुनन्दनः वाल्मीकाश्रममागत्य वासं चक्रे महायशाः। सोऽभिवाद्य ततः पादौ वाल्मीकेः पुरुषर्षभः पाद्यमर्घ्यं तथातिथ्यं जग्राह मुनिहस्ततः।
बहुरूपाः सुमधुराः कथास्तत्र सहस्रशः कथयामास स मुनिः शत्रुघ्नाय महात्मने। उवाच च मुनिर्वाक्यम् लवणस्य वधाश्रितम् सुदुष्करम् कृतम् कर्म लवणम् निघ्नता त्वया। बहवः पार्थिवाः सौम्य हताः सबलवाहनाः लवणेन महाबाहो युध्यमाना महाबलाः। स त्वया निहतः पापो लीलया पुरुषर्षभ जगतश्च भयं तत्र प्रशान्तं तव तेजसा। रावणस्य वधो घोरो यत्नेन महता कृतः इदं च सुमहत्कर्म त्वया कृतमयत्नतः। प्रीतिश्चास्मिन् पराजाता देवानां लवणे हते भूतानां चैव सर्वेषां जगतश्च प्रियं कृतम्। तच्च युद्धं मया दृष्टम् यथावत् पुरुषर्षभ सभायां वासवस्याथ उपविष्टेन राघव। ममापि परमा प्रीतिर्हृदि शत्रुघ्न वर्तते उपाघ्रास्यामि ते मूर्ध्नि स्नेहस्यैषा परा गतिः। इत्युक्त्वा मूर्ध्नि शत्रुघ्न मुपाघ्राय महामतिः आतिथ्यमकरोत् तस्य ये च तस्य पदानुगाः। स भुक्तवान् नरश्रेष्ठो गीतमाधुर्यमुत्तमम् शुश्राव रामचरितम् तस्मिन् काले यथाक्रमम्। तन्त्रीलय समायुक्तम् त्रिस्थानकरणान्वितम् संस्कृतम् लक्षणोपेतम् समतालसमन्वितम् शुश्राव रामचरितम् तस्मिन् काले पुराकृतम् तान्यक्षराणि सत्यानि यथा वृत्तानि पूर्वशः। श्रुत्वा पुरुषशार्दूलो विसंज्ञो बाष्पलोचनः स मुहूर्तमिवासंज्ञो विनिश्वस्य मुहुर्मुहुः। तस्मिन् गीते यथा वृत्तम् वर्तमानमिवाशृणोत् पदानुगाश्च ये राज्ञः स्तां श्रुत्वा गीतिसम्पदम्। अवाङ्मुखाश्च दीनाश्च याश्चर्यमिति चाब्रुवन् परस्परं च ये तत्र सैनिकाः सम्बभाषिरे। किमिदं क्व च वर्तामः किमेतत् स्वप्नदर्शनम् अर्थो यो नः पुरा दृष्टस्तमाश्रमपदे पुनः। शृणुमः किमिदं स्वप्ने गीतबन्धनमुत्तमम् विस्मयं ते परं गत्वा शत्रुघ्नमिदमब्रुवन्। साधु पृच्छ नरश्रेष्ठ वाल्मीकिं मुनिपुङ्गवम् शत्रुघ्नस्त्वब्रवीत् सर्वान् कौतूहलसमन्वितान्। सैनिकान् क्षमोऽस्माकम् परिप्रष्टुमिहेदृशः आश्चर्याणि बहूनिह भवन्त्यस्याश्रमे मुनेः। न तु कौतूहलाद्युक्त मन्वेष्टुं तं महामुनिम् एवं तद्वाक्यमुक्त्वा तु सैनिकान् रघुनन्दनः अभिवाद्य महर्षिं तं स्वं निवेशं ययौ तदा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 170तमः सर्गः।